निष्पत्ति अथवा आगम शास्त्रे उच्चारणम न मन्यते। क्यों जी? उच्चारणं तो भवति अकार उकार मकार पर्यन्तम् एव। परापश्यन्ति मध्यमा दशायां तो ततः पूर्वं सूक्ष्मवाक् या अनुच्चार्या विशेषता अर्धमात्रा सिता नित्या या अनुच्चार्या विशेषतः ततः अर्धमात्रातः अर्धमात्रा ये भवति अर्धेन्दु तस्य मध्ये भवति यत् बिन्दुः ये प्रणवादि ह्रिङ्कारा हिरिलेखा इत्यादि लिपीनां लेखनावसरे अर्धेन्दुः दीयते। तस्य अभ्यन्तरे किं भवति? बिन्दुः। बिन्दुर्भवति रोदिनी तथा भवति नादनादान्तशक्तिव्यापिनी समनी उन्मना इत्यादि रूपेण यत नादः उपरि उपरि गतिर्भवति तस्य नाम भवति उच्चारणम्। तो ईरणेन विधेन वीरताम् अत्र वीरताः वीरः नाम भवति वीरं विविधेन तथा अन्यत्र तु तन्त्रागमेषु विमर्शम् ईरयति इति वीरः, किन्तु अत्र महाकविना विविधेन विविधेन ईरणेन कदाचित् विमर्शं वीरयति कदाचित् विकल्पान् ईरयति एवं बहुविधं यत् नियामकं भवति कस्य साधकस्य तेन साधक वीरः वीरभावम् आसाद्य वाममार्गे वीरभावः प्रशस्यते वीराचारः प्रशस्यते। तो तत्र वीर इति पदस्य अत्र नानाविध विकल्पानां विमर्शस्य यद्वा उच्चारणम् उपरितः नाना नाम मूलकन्दनाभि हृदय कंठतालु इत्यादि नाना स्थानेषु यत् उपरि उपरि गतिर्भवति वृत्तेः उच्चारः भवति उच्चारणं भवति तन्त्रसारे अस्य नाम अस्यैव नाम उच्चारः। तो विविधेन उच्चारणेन वीरतां प्रपद्यमानो योऽयम् अक्षरगणः तं तन्त्रागम प्रसिद्धं त्रिधामकं बिन्दुनाद बीजरूपेण अवस्थात्रयवन्तम् अन्त्यमीशं मतभेदेन बिन्दुरूपं नादरूपं वा प्रविलय काले प्रवद्यते। तत्र महाकविना भगवत्याः एकैकं सूक्ष्मं सूक्ष्मतरं कारणं वा रूपं पुरस्कृत्य भगवत्याः अभ्यर्थना क्रियते। अस्मिन् मातरं स्तौति तो वर्णशक्ति रूपतया वर्णशक्ति पदवी नाम वर्णशक्ति रूपा त्वमेव असि इति आगमोक्त महात्म्यख्यापनेन मातरं स्तौति। वर्णशक्ति पदवी तद् वर्णानां या शक्तिः भवति अगजटादि वर्णानां तत्र ककार खकार गकार तत् एतेषां यत् शक्तिः शुद्ध शक्तिः सदाशिवः ईश्वरः शुद्धविद्या इत्यादि ककारादीनां यत् तत्र एतेषां तत्तत् तत्त्वानाम् अभिधायिनी या शक्तिर्भवति सा अत्र भवति वर्णपदशक्तिः। वर्णशक्तिः भवि मठे न सन्ति किं गतः? जी अस्मि स्वामीचरण। अच्छा अच्छा ग्रन्थः वर्तते? जी स्वामीचरण। तो वर्णशक्ति रूपा त्वमेवासि। तो वर्णशक्ति रूपा अत्र वर्ण स्फोटवादिनः अभूवन् पाणिनेः अपि गुरवः उपवर्षाचार्यः। उपवर्षाचार्य पाणिनेः गुरुः कः आसीत्? त्रिपाठी। जी स्वामी उपवर्षाचार्य एव स्वामीचरण। उपवर्षाचार्यस्य सिद्धान्ते वर्ण एव तु शब्दाः। तो यथा ये पश्चाद्भूता भूतैः शाब्दिकैः शब्दस्य अर्थयोः संधायिनी ईश्वरेच्छा एव तस्य शक्तिः इति प्रतिपादितम् एवं उपवर्षाचार्येण वर्णानाम् अर्थाविधायिनी या शक्तिः सा या ईश्वरेच्छा सा भवति शक्तिः इति प्रतिपादितम्। पूर्वमिदानीं तस्य अनुसर्तारः केचन एव अवशिष्टा आगमशास्त्रे तस्य किञ्चित् तस्य दिङ्मात्रम् उपलभ्यते। अत एव अत्र महाकविना वर्णशक्तिपदवी इति पदं प्रयुक्तम्। पठ्यताम् ईरणेन विविधेन वीरताम् ईरणेन विविधेन वीरताम् योऽयमक्षरगणः प्रपद्यते
यो अयम् अक्षरगणः प्रपद्यते अन्यमीशमसितं त्रिधामकम् अन्यमीशमसितं त्रिधामकम् अन्त्यमीशमसितं त्रिधामकम् अन्त्यमीशमसितं त्रिधामकम् वर्णशक्तिपदवी च चित्कला। वर्णशक्तिपदवी च चित्कला। तो वर्णशक्तिः इत्यस्य नहीं, वर्णशक्तिः इत्यस्य तत्र भवति वर्णशक्तिस्य समावेशः केवलं त्रिधामपर्यन्तं भवितुमर्हति। अकार उकार मकार पर्यन्तम् अवस्थात्रय पर्यन्तम् एव वर्णशक्तिः अकार उकारादि वर्णानां या शक्तिर्भवति, ये अकारस्य उकारस्य अकारस्य विश्वरूपत्वं यद्वा हकारस्य शून्यस्य हृल्लेखायाः तत्र अक्षराणां या शक्तिर्भवति तत् केवलं त्रिमात्रपर्यन्तम् अवसीयते। वेदेपि वर्तते, वेदेपि तत्र त्रिधा अर्धमात्रा स्थिता नित्या यानुचार्या विशेषता तत् त्रिधामात् ऊर्ध्वम् अन्त्यम् अंत्यमीशमसितं त्रिधामकं वर्णशक्ति पदवी च चित्कला। वर्णशक्ति पदवी अकार उकार मकार इत्यादि वर्णानां वा शक्ति। श्रीमद्भागवते वर्तते शिवम मणि त्रिपाठी जी ये प्रक्रियायां सप्तमे स्कंधे जी स्वामी जी। वाचि वैकारिकं मनः वाचम वर्ण समाम्नाये तमोंकारे स्वरेण्य से, अर्थात ओंकारम अकार उकार तमोंकारे स्वरे संपूर्णम वाक् प्रपंचम वर्ण मात्रकासु एव अंतर्भाव्यते। मात्रका प्रपंचः त्र्यक्षरेषु एव अंतर्भूतम्। अकारश्च उकारश्च मकारः सबिन्दुकः तं तु नादे महत्यमो। ओंकारः वाचम वर्ण समाम्नाये तमोंकारे स्वरेण्य से ओंकारम बिंदौ। यत्र यत् वर्ण चित्कला या प्रोक्ता सा चित्कला भवति बिंदुस्थानीय। ओंकारं बिंदौ नादे तु बिंदुः नादे ओंकारं बिंदु नादे च तं तु प्राणे महत्यमो। तो नादः नादांत शक्तिः प्राणात्मिका भवति। नादः भवति नादे भवति श्रीचक्रक्रमे नादांत नादः भवति चतुर्दशारः नादान्तः भवति बहिर्दशारः बहिर्दशारे भवन्ति पंच प्राणानां अधिष्ठात्री देवीनां पूजनम्। तत्र नादांत और नादांत और शक्ति शक्ति भवति प्राण नाग अपान इत्यनयोः संयोगात्मिका शक्तिर्भवति। तो एवं एषु कलासु नादे तन्तु प्राणे महत्यमं प्राणे महद् विश्वस्य तेजसः सर्गः। तो व्याप्ति मात्रा भवति, व्याप्तेः अनन्तरं भवति त्रिमात्रा तत्र भवति विश्वस्य तैजसः प्राज्ञ तुर्य आत्मा समन्वयात्। एवं प्राणस्य इंद्रियाणि मनस्योर्मो वाच वैकारिकं मनः वाचं वर्ण समाम्नाये तम ओंकारे स्वरेण से ओंकारं बिंदौ नादे च तं तु प्राणे महत्यमो। विश्वच्च अग्रे एक श्लोक अपरापि वर्तते। विश्वश्च तेजस प्राज्ञः तुर्य आत्मा समन्वयात् आत्मया ज्योत उपशांतात्मा आत्मस्थो न निवर्तते। वेदेषु यद्गत्वा न निवर्तन्ते तद्धाम परमं मम तद्धामस्य प्राप्त्युपायः सप्तमे स्कंदे अवधूत प्रह्लाद संवाद अग्निः सूर्यो दिवा प्राणिनः शुक्लो राकोत्तरं स्वरात् दिवाकर। विश्वोऽपि तेजसः प्राज्ञस्तूर्य आत्मा समन्वया। अग्रे तूर्य आत्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वा न पूर्वशः हाँ याज्यपशान्तात्मा ह्यात्मस्थो न निवर्तते। देवयाजमिदं प्रोक्तम प्राहु भूत्वा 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 अनुपूर्वशः भूत्वा न पूर्वशः। आत्मयाजी उपशांतात्मा आत्मस्थो न निवर्तते। जी। तो एवं त्रिधामकं वर्णशक्ति पदवी सा भवति चित्कला। तो सा चित्कला का खलु भवति एव यतो हि देवी अत्र स्तूयते। ईरणेन विविधेन वीरतां योऽयम् अक्षरगणः प्रपद्यते। यः अक्षरगणः नाम अक्षराणां समूहः। तत्र अक्षरगणः इति पदेन अकारादि अष्टवर्गाणाम् अपि ग्रहणं भवति।
अक्षरगणः इत्यनेन इतः पुरा अनया रीत्या चिद्गगनचन्द्रिकारीत्या तु अक्षरगणः अत्र द्वादशकलात्मकः सूर्यस्य चन्द्रमसः और वह्नेः कलान् आहत्य अक्षरगणः एतेषां कलानां यद्यद् वाचकानि यानि वाचकानि अक्षराणि भवन्ति तान् आहत्य अग्रे वक्ष्यति ये टीकाकारेण अपि एवमेव स्वीकृतं तन्वयि अनलार्कशशविग्रहः सति उन्मिषति अत्र विविधेन ईरणेन इत्यनेन वीरशब्दस्य व्युत्पत्तिः प्रदर्शिता इदं पद्यम् अवतारणग्रन्थेनैव व्याख्यातम् इति न पुनस्तत्र प्रयत्यते तदनंतर वर्णशक्ति पदवी च चित्कला त्रिधामकम वर्णशक्ति पदवी और चित्कला भवति चिदात्मिका ये षोडश वर्णात्मिका या चित्कला भवति द्वादश तत्र षण्ड वर्णान् अवसार्य षण्ढान् अवसार्य द्वादश स्वराणाम् एव हृदयम् आरभ्य द्वादशान्त तत्र आद्यन्तकोटिनिभालनादय इहोपाय इति ब्रुवतः इति प्रत्यभिज्ञासूत्रे अस्य आद्यन्तकोटयः भवन्ति हृदयम् आरभ्य द्वादशान्तपर्यन्तम् अथवा नाभिम् आरभ्य नासातः द्वादशाङ्गुल द्वादशाङ्गुलपर्यन्तं यत्र प्राणवायोः सञ्चारः भवति तद्भवति द्वादशान्तम् आद्यन्तकोटिनिभालनं तो तत्र आद्यन्तकोटिनिभालनं नाम द्वादश कलाः और वह्निरूप अच्छा अन्त्यमीशमपि तं त्रिधामकं वर्णशक्तिपदवी चित्कला आसामेव चित्कला इति नाम भवति स्वराणाम् और षोडश पक्षे तु ये सदाशैवी कला चित्कला भवति तत्र सदाशिवे चित्कलान्ते लीयते सचराचरं तत्र सप्तदशम्यां कलायां संपूर्णं सृष्टिप्रपञ्चं प्रविलीयते यावन्निरूपा प्राणापानरूपा च चित्शक्तिरूपा अनाहतांबर विसर्पिणी अनाहतनाद समुत्थानाधिष्ठानांबर विहरणशीला कला सा बाह्यपीठतः प्रभृति अनाहतांबर पर्यन्तम् अनाहतांबर हृदयाकाश पर्यन्तं यद्वा अनाहत इत्यस्य उपरि विशुद्धिचक्रस्य आकाशचक्रस्यपि अनाहतयन्तरभावात् अनाहतान्तरपर्यन्तं बाह्यैः उपचारैः मानसेश यावदर्चते तावदेव तन्मयी सति उन्विशति दिव्याः ये प्रायशः ये निरीश्वराः नास्तिका योगिनः भवन्ति ते भवन्ति असुतृपयोगिनः असुतृपयोगिनः केवलं स्वपौरुषयत्नं केवल तत्र कुम्भकम् अशीतिकुम्भकं प्रतिवारं कृत्वा यद्वा तस्य ताडनादिभिः और प्रच्छदनविधारणादिभिः एव ये भगवतीं कुण्डलिनीम् उत्थापयितुम् इच्छन्ति ये भक्ताः आस्तिकाः ते कुण्डलिन्यां भगवती बुद्धिं ये तत्र भगवत्याः स्थिति योगीनां शरीरे योगीनां विग्रहे योगीनां मूलाधारे भगवती कुण्डलिनी रूपेण तिष्ठति देवी भगवती दिव्याः शक्तिपीठानां निरूपणावसरे यथा शालग्रामशिलायां तुलसी रूपेण तिष्ठति एवमेव योगीनां हृदये हिरण्यलेखारूपेण तिष्ठति अथवा मूलाधारे कुण्डलिनी रूपेण सा एव भगवती या पूजा अर्चना उपचारादिभिः जनैः समर्ज्यते सा योगीनां मूलाधारचक्रे कुण्डलिनी रूपेण तिष्ठति ते भवन्ति असुतृपयोगिनः यदि समुद्धरन्ति यदयो हृदि कामजटा असुतृपयोगिनां उभयतोऽप्यशुभम् असुखं भवतः तो ते केवलं प्राण स्वपौरुषयत्नमाश्रित्य ये कुर्वन्ति ते भवन्ति ये ते योगिनः तेषाम् अत्र प्रसङ्गः ये अनाहतांबरपर्यन्तं ये कुण्डलिनी मठात्कारेण उत्थापयन्ति ये आसन्न संवेगाः ये संवेगानां तीव्रता पुरस्सरं भक्तिभाव पुरस्सरं ये कुण्डलिनीं प्रार्थयन्ति कुण्डलिन्यां भगवती बुद्धिं निधाय यदु 37 तत्व निगृहीता भगवतीं कुण्डलिनी मूलाधारे नादश्रवणादि केनचित् गुरुपदिष्टेन अन्यतमेन मार्गेण प्रबोधयित्वा इति आगमवचनम् अनुसृत्य ते तत्र सा तु कुण्डलिनी कश्चित् जडशक्तिः न भवितुमर्हति अतैव अत्र प्रोक्तम् अनेन अतीव
शोभनं प्रोक्तं बाह्यैरुपचारैर्मानसैश्च यावदर्च्यते तावदेव तन्मयी सति उन्मिषति ध्याने समाधौ आविर्भवति इति इति एतद् आगमोक्तं साधनमार्गम् उपन्यस्यन् ये आगमोक्तं साधनमार्गं बाह्यर्चा विहीनस्य दुर्लभा कौलिकी स्थितिः इति कस्मिंश्चित् वामकेश्वरे न जाने कस्मिंश्चित् अन्यतन्त्रे लिखितम् बाह्यार्चनम् अभ्यर्चनम् उभयोः एव सहैव किं भवति अनुष्ठानम् अपेक्षते केवलं बाह्यार्चनायां ये रताः तेषामपि नातिशस्तं ये केवलं मन्तर्मुखतया एव भगवतीम् आरिराधिषन्ति तेषाम् अभिमतं न समीचीनं ये उभयत्र बाह्ये चक्रविग्रहयन्त्रादौ पूजनं कुर्वन्ति गुरुशरीरे स्वच्छन्दे किं लिखितं देवी भगवती कुलचक्रं क्व भवति कुलपूजनं क्व भवति चक्रे मंडले मूर्तिविग्रहे गुरुशरीरे वन्नौ वेद्यां मंडले और शक्ति शरीरे शिष्य शरीरे तत्सर्वत्र पंच भगवत्याः षडध्यात्मकं प्रपंचं विभाव्य तत्र भवति कुलपूजन ये कुलपूजायां रताः तेषां कौलिकी स्थितिर्भवति बाह्यार्जने निरताः अभ्यन्तरे विभवति यदा कश्चैत्रः मैत्रं देवदत्ताय मैत्रं प्रति किमपि ब्रूते सत्वतीव विद्वान् पंडिताः सद्गुणाः अतीव गुणाढ्यः तेन मैत्रः प्रसीदति तो यद्यपि मैत्राय प्रत्यक्षं किं न उच्यते अन्यपुरुषाय श्लाघ्यमानः मैत्रः प्रसीदति एवमेव तत्र वचोभिः मूर्तिविग्रहादौ सम्बुद्ध्य भगवत्याः या प्रशस्तिर्भवति तया विश्वव्यापिनी भगवती पराम्बा एव प्रसीदति बाह्यैरुपचारे मानसैश्च यावदर्च्यते तावदेव तन्मयी अनलकशशिविग्रहा सती उन्मिषति ध्याने समाधौ आविर्भवति इत्येतत् आगमोक्तं साधनमार्गम् या नलार्कशशिविग्रहा कला या नलार्कशशिविग्रहा कला नाहताम्बरविसर्पिणी शिवे नाहताम्बरविसर्पिणी शिवे पीठतः प्रभृति यावदर्च्यते पीठतः प्रवृत्ति यावदर्चयते तावनुन्मिषति तन्मयी सती तावदुन्मिषति तन्मयी सती पीठतः प्रभृति पीठात्रागे वक्ष्यमाण पीठाः कामपूर्ण जकारादि पीठाः और अर्थांतरे अत्र त्रिकेषु मातृकाक्षराणि एव पीठ इति पदेन निर्दिश्यन्ते अकारादयः या अनल अर्कशशिविग्रहा कला अनाहतांबर विसर्पिणी शिवे हे शिवे या तव कला अनाहतादिषु एकस्तु अनाहत पक्षे द्वादश षण्ढवर्ज्याः द्वादश स्वराः एव भवन्ति द्वादशदलेषु और द्वितीयः भवति ये कंपम गंपम घंपम गंपम ये मरीचीनां येषाम् अक्षराणि द्वे द्वे कृत्वा येषां द्वादश संख्या पूर्यते तो या कला चित्कला अनाहते संसरपति विसर्पिणी तत्र नादरूपेण संसरपति तो या अनलार्कशशिविग्रह तव कला अनाहतांबर अनाहताकाशे हृदयाकाशे या संसर्पति पीठतः प्रवृत्ति यावदर्च्यते पीठम् आरभ्य और तव यत् तत्र रूपं तत्र प्रकाशात्मकं विग्रहं यावत् अर्च्यते तावदुन्मिषति तन्मयी सती तन्मयी तादात्म्यं तत्तदाकारतां प्राप्ता भवति उन्मिषति अर्थात साधकस्य साधकं प्रति आविर्भवति तत्र अनाहते तद् एकः श्लोकः ततः पुरापि अस्माभिः कदाचित् उल्लिखितम् आनन्दलक्षणमनाहतनाम्नि देशे नादात्मना परिणतं तव रूपमीशे प्रत्यङ्मुखेन मनसा परिचीयमानाः शंसन्ति सलिलैः पुलकैश्च धन्याः तो तादृशं अनाहतांबर विसर्पिणी सती नादात्मना परिणतां ये योगिनः
ध्यायन्ति अन्तर्मुखतया त एव धन्याः तेषां बहुकारः अस्मिन् श्लोके क्रियते। तो यावदर्च्यते अर्च्यते इत्यनेन एको विमर्शः विश्वाहंकृति पुष्पे या पूजा सा पूजा मत एकस्मिन् गाथायां महार्थमञ्जरीकारः लिखति ये बाह्य अर्चना ये तत्पूजा न भवति मंत्रपुष्पादिभिः सुलभानि विश्वपते ताम्बूलासव पुष्पाणि। ये भगवान सर्विश्वात्मकः भगवान परमेश्वरः तस्य गृहे ताम्बूलासव पुष्पादीनि यत् तस्मात् मनुष्यैः यत् समर्प्यते तस्य का न्यूनता। किन्तु तत्र विश्वाहंकृति पुष्पैः या पूजा सा पूजा मता विश्वात्मना ऐक्यं विधाय यह तादात्म्येन यह विमर्शः तस्य नाम भवति पूजा। सा पूजा भवति कीदृशी मानसी पूजा और बाह्य पूजा गंधाक्षत पुष्प इत्यादि भी। तो एवं विधां पूजां विधाय तावद उन्म पीठतः प्रवृत्ति यावदर्च्यते तत्र पीठतः प्रवृत्ति मूले काम और नाभौ पूर्णगिरि और आज्ञायां तत्र जालंधर। किंतु अस्मिन् मते पीठः यत्र पीठेश्वर्यः महाघोरा मोहयन्ति मुहुर्मुहुः इत्यस्य व्याख्याने पीठे पीठेश्वर्याः अकारादीनाम् अधिष्ठात्र्यः देव्यः। आभिः एगो वेदे एकः मंत्र आयाति वो भवि भट्ट जी ये त्वयासी संगीता पठिता नव चत्वारिंशत्तमोऽध्याय। ये पूर्ण रूपेण तो न पठित स्वामी चरण केवलम दश पूषन् पूखन्नेकर्षेयम सूर्य प्राजापत्य व्यूहरश्मीन् समूह तेजो यत्ते रूपं कल्याणतमं वर्तते तत्ते पश्यामि योऽसा वसौवादित्ये पुरुषस्सोऽहमस्मि। तो अत्र श्रूयताम् ये एकस्य सूर्यः बहिर्वर्तते आकाशे उदेति अपरः सूर्यः नादात्मना हृदये अनाहत चक्रे संसर्पति तस्य नाम भवति चित् सूर्यम्। यो यस्त्वचक्षुश्रवणरसना घ्राणवाण्यङ्घ्रिपाणि पायूपस्थस्थितिरपि मनो बुद्ध्यहङ्कारमूर्तिः तिष्ठति अंतर बहिरपि च जगत भासयन् द्वादशात्मा मार्तण्डन्तं सकलकरणाधारमेकम्। एक तत्र एकं मार्तण्डं तं सकलकरणाधारमेकं प्रति पिण्डाण्डे सकलकरणाधारं दश इन्द्रियाणां मनोबुद्ध्यादीनाम् आधारः और बहिः सूर्यः किं भवति चंद्रमा कुज बुध गुरु शुक्र शनि राहु केतु इत्यादीनाम् आधारः। यद् सर्वे सौरमण्डले तस्यैव परितः परिभ्रमन्ति न वा। तो एक एव स एव सूर्यः हृदये नादात्मना संसर्पति स एव चित् सूर्य इति नामधेयः स एव सूर्यः ब्रह्माण्डे यस्मै अर्घ्यादिकं दीयते स सूर्यः बहिरपि च एक एव स एकः इति तैत्तिरीयश्रुतिः अपि ब्रवीति। तो तत्र एकस्यैव सूर्यस्य बाह्याभ्यन्तर स्थानात् पीठतः प्रवृत्ति यावदर्च्यते स यावत् पीठः तत्र स्वशरीरे केषाञ्चित् मते गुरोः सहस्रारचक्रे गुरोः यद्ध्यानं भवति तस्य गुरोः अनाहतचक्रे संसर्पन् नादात्मिका भगवती भाव्यते। गुरोः अनाहतचक्रे नादात्मना संसर्पयतीं भगवती बाह्योपचारैः अर्थात बाह्योपचारे यथा मंत्र विग्रह इत्यादौ और अभ्यंतरे विमर्श पुष्पैः पूर्णाहंकृति पुष्पैः या विश्वाहंकृति पुष्पैः या पूजा सा पूजा मत। तो उभय विधां पूजां विधाय भगवत्याः पारमार्थिकं रूपं साधकस्य कृते आविर्भवति तच्च रूपं साधकस्य प्रत्यगात्म रूप एव। तो अत्र शिवे इति संबोधनम् उन्मिषति इत्यस्य स्थाने उन्मिषति इति पाठान्तरं साधु। उन्मिषति उन्मिषति तत्र उन्मेषः इति ये उन्मिषति इति पाठः समीचीनम् इति पाठः। तत्र उन्मिषति तावदुन्मिषति तन्मयी सति तावदुन्मेति तत्र अस्य किं वर्तते
उन्मेषः उन्मिषितम् उन्मिषिता उन्मिषितम् उन्मिषितम् उन्मेषः उन्मिषितम् उन्मिषिता उन्मिषितम् अस्य कोटयः सन्ति उन्मेषस्य तन्त्रसारे अस्य बहु तत्र विस्तरः वर्तते तो यावत् तावत् उन्मिषति उन्मिषत्ता उन्मिषितम् उन्मिषिता उन्मेषः उन्मिषत्ता उन्मेषः उन्मिषति उन्मिषितम् तो उन्मिषति तो द्वितीय उन्मिषसि इति संबुध्यन्ते वि समीचीनं तावद् उन्मिषति तन्मयी सति उन्मिषति उन्मेषं प्राप्तुं तो उन्मेष एव भगवत्याः स्वरूपम् उन्मेष एव भगवत्याः स्वरूपं भवति एकचिन्ता प्रसक्तस्य यावत् स्यात् अपरोदयः उन्मेषः स तु विज्ञेयः स्वयं तमुपलक्षयेत् एकचिन्ता प्रसक्तस्य यतः स्यात् अपरोदयः एकचिन्तायाः तत्र वृत्तिविसर्जने चिन्तन द्वयोरन्तराले एकायाः चिन्तायाः अस्तमितायां द्वितीयस्य यतः उदयः भवति तस्य उन्मेष तस्य नाम एव उन्मेषः तो तावद् उन्मिषति उन्मिषति इत्यत्र उन्मेष इति स्वातन्त्र्येण उन्मेष इति सम्बुध्यन्तं मापि स्यात् उन्मेषः इत्यस्य उन्मिषति उन्मिषति उन्मेषः तत्र आविर्भवति तावत् उन्मिषति तन्मयी सति यतो हि भगवती ये भगवती तन्मयी अर्थात उन्मेषमयी अतएव उन्मिषति इत्यप्यस्य पदसंगतिः समीचीनं प्रतीयते तैर् वर्णान्तराणां ग्रासो न तु येषां मच्छात्र तेज आकारस्यैव विजृम्भां प्रापिताः सर्गस्थिति हेतुत्वेन शक्तिरूपत्वेन च मातृकारूपा शक्तिरूपत्वेन च लयहेतवोऽपि तो येषां बीजाक्षररूपत्वात् मनवो मन्त्ररूपा ये अग्रिमेण अस्य अर्थसंगतिः भवति निर्जनस्थितिलय प्रथात्मिके निर्जन स्थिति लय प्रथात्मिके ग्रासनित्यनिरवग्रहोदयः ग्रास नित्य निरवग्रहोदयः जृम्भितस्त्वदनुपाक्षदीपितो जृम्भितस्पदनुपाक्षदीपितो प्यष्टकम् अनुरुमे तवासनम् द्वैष्टकं मनुरुमे तवासनम् पुरा यत् पीठ इति पदेन यत् प्रोक्तमासीत् तस्य उपरि द्व्यष्टकम् अर्थात् षोडशात्मकं षोडशस्वरात्मकं भगवत्याः हे उमे हे भगवती तव आसनम् अकारादयः षोडशस्वरान् बीजाक्षररूपत्वात् मनवो मन्त्ररूपाः अकारादीनां षोडशानां मन्त्रात्मकत्वं वर्तते शारदा कि कस्मिंश्चित् तन्त्रविशेषे श्रीविद्यार्णवे नम ईशान गुरुदेव पद्धत्यां एकस्मिन् तन्त्रविशेषे एकैकस्य वर्णस्य स्वरूपं निर्मितम् आकारः पञ्चकोणात्मकः अस्य अकारस्य अधिष्ठात्र्या देव्याः स्वरूपं कति मुखाः कति भुजाः कति कीदृशी किं वर्णम् इत्यादि स्वरूपं तत्र निरूपितम् एकैकस्य वर्णस्य तो सर्वेपि अकारादिवर्णाः बीजाक्षररूपत्वात् यद्वा बीजाक्षर तत्र प्रसिद्धं वायु अकार इत्यादीनाम् अनुत्तरत्वम् आकारादीनाम् इकारस्य इच्छाशक्तिः उकारस्य आयु इत्यादीनां तत्र ज्ञानेच्छाक्रिया इत्यादि शक्तीनां प्रसरत्वात् बीजाक्षररूपत्वं मनवो मन्त्ररूपाः स्वराः भवन्ति स्वस्मिन्नेव राजते इति स्वराः ककारादि अक्षराणां संयोगेन ते सर्वे आहत्य मन्त्ररूपाः भवन्ति यद्वा स्वराणामेव तत्र यतो हि अग्रे वक्ष्यति द्व्यष्टकं मनुरुमे उमे तवासनं तत्र द्व्यष्टक इति आग्रहात् केवलानां स्वराणामेव केवलानाम् अत्र उल्लेखः वर्तते सर्गस्थिति हेतुत्वेन शक्तिरूपत्वेन च मातृकारूपाः शक्तिरूपत्वेन च लयहेतवोऽपि सर्गस्थिति हेतुत्वेन शक्तिरूपत्वेन मातृकारूपा
और शक्तिरूपत्वेन च लयहेतवोऽपि। सर्गस्थिति हेतुत्वेन शक्तिरूपा और लय हेतुत्वेन शक्तिरूपा ते च आकारस्यैव जृम्भां विस्तारं प्रापितः। आकारस्यैव ते च आकारस्यैव जृम्भां विस्तारः विस्तारं प्रापिताः शाक्तैश्च साधकैः साधनपथ्यसमालम्बनेन प्रदीपिता सन्तो मनवो मंत्ररूपाः। तो अत्र मनवो मंत्ररूपा सर्वेपि ये आकारादि स्वराणां स्वातन्त्र्येण मंत्रात्मकत्वं वर्तते। मंत्राणां मातृका देवी प्रसिद्धं तत्र लिखितं कस्मिन् देव्यथर्वे। ये देव्यथर्व शीर्षे वर्तते, क्वचित् अन्यत्रापि वर्तते। देव्यथर्व शीर्षे मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्य साक्षिणी। तो अत्र वर्णानां अकारादि वर्णानां मंत्रात्मकत्वं यावत्तु निर्विवादः। तैरवर्णान्तराणां ग्रासो न तु तेषां वर्णान्तरैरिति अग्रासेन नित्यं तेषां निरवग्रह उदयः। तो सर्वेपि इतरेषामेव वर्णानां स्वरेभ्यः एव ग्रासः भवति। ग्रासः नाम अकारः पूर्वं, तदनन्तरं कश्चित् वर्णस्य ककारादीनाम् अकारसंयोगेन दीर्घ इत्यादि ककार इकार उकार इत्यादि संयोगेन एतेषाम् उच्चारणं भवति, पुनः अकारे एतेषां समावेशः भवति। तो एवं अत्र एवम् अभिप्रेतं वर्णान्तरैः तैः वर्णान्तराणां ग्रासः, तैः स्वरेभ्यः एव इतरेषां वर्णानां ग्रासः भवति। तत्र ककारादीनां स्वराणाम् अन्तरेण उच्चारणे येषाम् उच्चारणं न सम्भवति। अकारादिभ्यः एवं भवति ककारादीनाम् उत्पत्तिः, पुनः ककारादीनाम् अकारे पर्यवसानम्। तर्हि ये उपनिषत्सु वर्तते। ओंकारेण सर्वा वाक् संतृण्णा, अकारेण सर्वा वाक् संतृण्णा। तो अकार इति युक्ते सर्वेषाम् एव स्वराणां ग्रहणं भवति। अकारेण सर्वा वाक् संतृण्णा यथा शङ्कुना पर्णानि संतृण्णान्येवम् अकारेण सर्वा वाक् संतृण्णा। ओंकारस्य अपि क्वचित् वर्तते। ओंकारेण सर्वं संतृण्णम् इत्यपि उपनिषत्सु वर्तते, किन्तु अकारेणैव सर्ववाक् संतृण्णम् इति पाठः समीचीनम्। अद्य रामचन्द्रमहाभागा न सम्प्राप्ता। आचार्य चरण कमलेभ्यो अच्छा, हाँ, सन्ति, भवान् अपि सन्ति। नमः। अत्र वर्णानाम् एकस्मिन् तु अकारेण यस्य कस्यापि वर्णस्य पूर्वान्तौ अनुभावयेत् एकः उपायः वर्तते विज्ञानभैरवे। यस्य कस्यापि वर्णस्य पूर्वान्तौ अनुभावयेत् शून्यया शून्यभूतौ सौ शून्याकारः पुमान् भवेत्। अस्य समाधिः आत्मनः सर्वव्यापकत्वम् तत्र अनुसन्धित्सया तस्य उपायः वर्तते। अनुसन्धित्सोः कृते उपायः वर्तते। यस्य कस्यापि वर्णस्य ककार अकार चकार यत्किमपि यं कमपि शब्दम् आदाय तस्य शब्दस्य पूर्वम् और पश्चात् च किं भवति, तत्र तस्य ध्यानेन भैरवी व्याप्तिः अर्थात् आत्मनः सर्वव्यापकत्वम् अनुभूयते। वृत्तिविसर्जनं भवति। वृत्तिविसर्जने वृत्त्यात्मक वृत्तिविशिष्टासु वृत्तिषु स्वरूपे तत्र दृष्टुः स्वरूपावस्थानम् अपि भवति। तस्य कृते अकारे अकारात् अर्थात् स्वरेभ्यः एव वर्णानाम् उत्पत्तिः, इतरवर्णानाम् व्युत्पत्तिः स्वरेभ्यः एव एतेषां ग्रासः। निर्जनस्थितिलयप्रथात्मिके निर्जन इति निर्जन एकान्तः यद्वा निर्जनः सृष्ट्यादिवर्ज्यः। निर्जनस्थितिलय प्रथात्मिके यावत् सृष्टेः पूर्वं यद्वा निर्जनिः जनि प्रादुर्भावे तत्र निर्जनस्थितिः भवति। सशिक्षोन्मेषात् प्राग्भूता पूर्ववर्ती स्थितिः निर्जना स्थितिः। यावत् किमपि न तत्र न सदासीत् नो सदासीत् इत्यादिभिः या निर्जना स्थितिः
तस्य निर्जनस्थितिः लयप्रथात्मिके ग्रासनित्यरव अवग्रहोदयः इतरेषां वर्णात्र यतो हि विमर्शप्राधान्येन तत्र कालकर्षिण्याः भगवत्या आद्यायाः स्तवनं विमर्शप्राधान्येन भवति तर्हि एव मूर्तिविग्रहादौ भगवती शिवस्य उपरि वक्षसि तिष्ठन् ध्यायते शिवस्य उपरि एव भगवत्याः स्थानं वर्तते अर्थात् विमर्शप्राधान्येन प्रकाशात्मकः शिवः तत्र समवत्स्यते तस्य उपरि विमर्शात्मिका भगवती सदैव जागर्ति तो तत्प्राधान्येन स्वराणां मातृकाक्षराणाम् एव भगवत्याः विग्रहात्मकत्वं तत्र मातृकाक्षरेषु स्वराणाम् एव भगवती तत्र भवति किं स्वराणामेव तावत् मंत्रात्मकत्वम् और स्वराणाम् इतरवर्णानां ग्रासकत्वम् यथा अस्य याज्ञवल्क्यशिक्षायां भवति शिवं मणिजी याज्ञवल्क्यशिक्षायां याज्ञवल्क्यजी लिखति वेदपाठ समये स्वराणां वर्णानाम् उच्चारणं कथं क्रियते यथा बिडालः शावान् शावकान् बिडालान् सशिशून् आदाय इतस्ततः नयति एवं स्वरेभ्यः व्यञ्जनानि ककारादि व्यञ्जनानि नीयन्ते स्थानान्तरं नीयन्ते तत्र स्वराणां नित्यत्वं स्वीक्रियते वैदिकैरपि स्वराणाम् एव तत्र नित्यत्वं नाम वैदिकेषु तु सर्वेषाम् एव नित्यत्वम् अस्ति एव किन्तु उच्चारणसमये ककारादि उच्चारण समये ककार पूर्ववर्ती अकारः अकारम् अनुच्चार्य ककारस्य उच्चारणं न भवितुं शक्नोति भवति वा न भवति स्वामिन् ककारम् उच्चारयित्वा ककारः पूर्ववर्ती यस्मात् यस्य विना ककारस्य उच्चारणं न अभूत् तस्मिन् आकारे तस्य विलयः भवति तो एवं ककारादि व्यञ्जनानां ग्रासकत्वं भवति कस्य स्वराणां निर्जन स्थिति प्रलय प्रथात्मिके अत्र देवी एव मातृकाक्षरात्मिका स्वरात्मिका सती सा एव इतरेषां वर्णानाम् आरोभङ्ग्या तेषां यत्किमपि ये आर्थिसृष्ट्यां तेषां ये पर्यायाः सन्ति तेषामपि उत्पत्तिस्थितिः जगज्जन्मादि हेतुत्वम् आपाततः भगवत्या भवति और तेषां ग्रासनित्यनिरवग्रहोदयः जृम्भितस्तदनुपाक्ष त्वदनुपाक्ष तदनुपाक्षदीपिकः नेत्रम् उपगतः उपाक्षो द्वेष्यः द्वेष्यो हि अक्षिगतम् अक्षिगत उच्यते द्वेष्यो हि अक्षिगत उच्यते तदनुपाक्षदीपितो द्व्यष्टकम् मनुरुमे उमे तवासनम् ग्रासनित्यरवग्रहोदयः अग्रासेन नित्यं निरवग्रह अप्रतिपत्थ उदयो यस्य स तथा भूतः जृम्भितः अकारस्य जिरिम्भां विस्तारं प्रापितः तदनुपाक्षदीपितः अक्षं नेत्रमुपगतम् उपाक्षो तद अनु उप अक्षदीपिको इत्यस्य अर्थः विच्छेदः शक्यते तदनु पश्चात् जृम्भितायाः त्वयाः अकारादिरूपेण अनुपाक्षदीपिको अनुपश्चात् भूत पश्चात् यः सन्निकर्षादि विधौ अक्षदीपिको अकारादि क्षकारांत मातृकाक्षराणां सन्निधौ सन्निधिभिः उद्दीपिता कथं रामचन्द्र महाभाग जिनिम्भितस्तदनुपाक्षदीपिको द्व्यष्टकं मनुरुमे सवासनम् तो एवं अकारादीनां उत्पत्ति स्थिति लय इत्यादि हेतुभूतं वर्णाक्षरं ये स्वरः अकारादि वर्णाः अकारादि स्वराः त्वदनुपाक्षदीपिको तव सन्निधौ अक्ष इति तत्र अकारः सर्वं व्याप्नोति तो सर्वं व्याप्य व्यापक भावम् उद्दिश्य अक्षदीपिकः यद्वा नेत्राणां दीपितः यत् द्व्यष्टकम् अर्थात ये षोडश भावं षोडश प्रकारं प्राप्तः
स्वरवर्गः तव आसनं भवति। एवं अस्य पदसंगति। यद्यपि ये टीका यस्य व्याख्यात्रिणा अस्य अनुपाक्षदीपिकाः अक्षं नेत्रमुपगतम् उपाक्षो द्वेष्यः। तो उपाक्ष्यः द्वेष्यः द्वेष्यो हि अक्षिगत उच्यते, स न भवति इति अनुपाक्षः स्निग्धः। अनुपाक्षः स्निग्धः तव येनुपाकाः स्निग्धाः भक्ता इति यावत् अनुपाक्षदीपितो दीपितः तेभ्यः तैर्दीपितः साधनमार्गेण वीर्यवत् कृतः। दीपितः द्व्यष्टकं द्विवृत्तं द्विरावृत्तम् अष्टकं द्व्यष्टकं षोडशस्वराः तव आसनम् आस्यति अस्मिन् इति नित्यासनम् आधारपीठ इति यावत्। इंद्रियवृत्तेः स्वविषयीभूत भूतभावसंहारः श्मशानम्। अत्र भगवत्याः ये श्मशानमसि वीरहृद्गतं तत्र श्मशानम् इति ये प्रायशः यत्र ये पितृवनं यत्र वन्त्येष्टि भवति तस्य नाम एव श्मशानम् इति जनैः एवं भाव्यते। किन्तु अत्र पारमार्थिकं श्मशानं अन्य आगमान्तरे भ्रूमध्ये एव श्मशानं। यत् भूमध्ये पञ्चतन्मात्राणां सम्पूर्णं दृश्यप्रपञ्चं तत्र पाथ्यते भ्रूमध्ये, अत एव भ्रूमध्ये एव श्मशानम् इति आगमान्तरे प्रसिद्धम्। अत्र तु इन्द्रियवृत्तेः स्वविषयीभूतभावसंहारः श्मशानम्। इन्द्रियवृत्तीनाम् इन्द्रियाणि इन्द्रियेभ्यः परा हि अर्था, अर्थेभ्यश्च परं मनः। इन्द्रियवृत्तीनां शब्दस्पर्शरूपरस गन्धानाम् इन्द्रियेषु समाहारः भवति श्मशानम्। महालय प्रकाशे तृतीयपद्ये बहिस्तत्करवीरस्वरूपम्। यत् करवीर महाराष्ट्रेषु क्वचित् करवीरपीठः वर्तते, महाराष्ट्रे कर्णाटके वा करवीरपीठः, तत्र महाराष्ट्रे कश्चित् करवीरपीठः वर्तते, देव्याः भुवनेश्वर्याः स्थानं वर्तते, अभ्यन्तरे करवीर नाम श्मशानम् एव पितृवनम्। अयमर्थः बहिस्तत् सर्ववृत्तीनाम् उपशमनं करवीराख्यश्मशानरूपम्। यत्र सर्वाविवृत्तयः उपशान्ताः भवन्ति तत्र भवति श्मशानम्। इन्द्रियेभ्यः परा यर्था, यर्थेभ्यश्च परं मनः। इन्द्रियाणि शब्दस्पर्शरूपरस गन्धतन्मात्रासु प्रविलीयन्ते, पञ्चतन्मात्राः मनसि प्रविलीयते। इन्द्रियाणि इन्द्रियेभ्यः परा यर्था, यर्थेभ्यश्च परं मनः। मनसस्तु परा बुद्धि, बुद्धिरात्मा महान् परा। महतः परमव्यक्ता, महान् अहंकार, महत्तत्वम् और अव्यक्तं भवति श्मशानम्। तत्र सम्पूर्णं सृष्टिप्रपञ्चं कारणावस्थया अवतिष्ठति, तस्य नाम भवति श्मशानम्। आगम स्वच्छन्दतन्त्ररीत्या 8 श्मशानानि सन्ति। तेषामपि स्वच्छन्दभैरवस्य अर्चनावसरे तस्य मूर्तिमण्डलादिनिर्माणे 8 श्मशानानाम् अर्चनं क्रियते। किन्तु अत्र करवीरस्यैव बहिस्तत् करवीररूपकं। यदभ्यन्तरे यद् विशिष्टासु वृत्तिषु उपशान्तासु वृत्तिषु यद्भवति तत् करवीराख्यश्मशानं स्वाभ्यन्तरे भवति। एवं स्थिते साम्प्रतं यथाक्रमं सविकल्प निर्विकल्प समाधिरूप श्मशान करवीराख्यश्मशानरूपतया तत्र निर्विण्णम् अन्यत् तत्र किं भवति करवीररूप श्मशाने एवं स्थिते साम्प्रतं यथाक्रमं सविकल्प निर्विकल्प समाधि रूप श्मशान करवीराख्य श्मशान रूपतया मातृमहात्म्य प्रख्यापनेन मातरं स्तौति। ये इदानीं ये अशास्त्रज्ञाः यद्वा किञ्चित् सम्पूर्णं भैरवशास्त्रं भगवता परमेश्वरेण ये असुरादीनां व्यामोहाय निर्मितम्। ये गुरुमुखात् आगमशास्त्रं यैः अधीतं गुरुपरम्परातः आगमशास्त्रोक्त चर्या ध्यानादौ ये निरतापेषाम् एव सिद्धिरासन्ना भवति। अन्ये तु दन्द्रभ्यमाणाः, ते सर्वे ते यत्नतः अपि परमेश्वरेण भ्रामिताः और तेन परमेश्वरे विप्रलम्भकत्वदोषः नैव आयाति। कथं न आयाति? यतोहि तेषां ते अन्यथा नीयमानाः
ये साधकाः सन्ति तेषां बाधां न करिष्यन्ति। ते विचित्रासु विचित्रासु पद्धतिषु नियोजिताः। तो ये अत्र अशास्त्रज्ञाः अर्धप्रबुद्धाः वस्तुतः श्मशानम् एव इच्छन्ति। ये भर्तृहरेः कस्य श्लोकः वर्तते, ये बहुधा स्मर्यते, जीव शिवं मणि मंत्राराधन तत्परेण मनसा नीता श्मशाने निशा दृष्टा काणवरा वराटिकापि जनमया तृष्णे धुना मंचमा। ये निर्वेद एव श्मशानो यत्र वस्तुतः पुरा एक उत्खातं निदिशंकया क्षितितलं धुमाता गिरेर्धातवः निस्तीर्णं सरितां पतिः निपतयो यत्नेन संतोषिता मंत्राराधन तत्परेण मनसा नीता श्मशाने निशा कृष्णे जृंभसि पाप कर्म निरते नाद्यापि संतुष्यते दृष्टा काणवराटिका अपि जनमया तृष्णे धुना मंचमा। ये तृष्णया ये तृष्णाम् अनुसरन्ति ते वस्तुतः श्मशानं प्राप्नुवन्ति। ये योगिनः वृत्तम् इच्छन्ति ते स्वशरीरे श्मशानं वृत्तिविसर्जन पूर्वकं भ्रूमध्ये दृष्टिम् अवष्टभ्य तत्र भवन्ति। तेषां कार्यसिद्धि नाम तेषे समाधिं प्राप्नुवन्ति। समाधि सुखस्य समाधि सुखम् आस्वाद तैः समाधि सुखम् अनुभूयते। बहिस्तत् करवीर रूपम् अभ्यन्तरे वृत्ति विसर्जनेन तत्र चित्तरूपं चित्तसमाधि सर्वे तत् मात्रमः नित्यभाति रुचि विश्वघस्मरम् यत्यभाति रुचि विश्वघस्मरम् दुर्निरीक्षमपि सन्निकेतनम् दुर्निरीक्षमपि सन्निकेतनम् त्वं श्मशानमसि वीरहृद्गतम् संशंसानमसि वीरहृद्गतम् ईणवृत्ति करवीरमिज्यसे। शीलवृत्तिकरवीरमिज्यसे। यः तृष्णावशात् श्मशाने गत्वा कश्चित् श्मशान साधनं कृत्वा कश्चित् धनादिलाभः भविष्यति मारणं मोहनोच्चाटनादिकं कृत्वा तत्र प्राप्स्यामः द्रव्यादिकं प्राप्स्यामः जनान् वशीकृत्वा सिद्धः भविष्यामि इति ये तृष्णया भ्रामिताः ते क्व गच्छन्ति बाह्यश्मशानं गच्छन्ति। किन्तु ये भगवत्याः पारमार्थिकं स्वरूपं शास्त्रमुखेन गुरुमुखेन परम्परातः अधिगत्य तेषां श्मशानं कुत्र भवति निर्विण्णानां। ये योगिनः प्रणीत विरहद ऐषणा त्रितयवतां योगिनां हृदये यत्र कापि वासना नावशिष्टा किमपि तेषां हृदये ऐषणा नैव अवशिष्टाः प्रपञ्चातीता प्रपञ्चात् अस्पृष्टाः निष्प्रपञ्चा जननि मामव निष्प्रपञ्चम् प्रपञ्चोत्तीर्णं प्रपञ्चोत्तीर्णः परमेश्वरः क्व मृग्यते क्व अन्विष्यते। प्रपञ्चे तु क्वापि भवितुं न शक्नोति। प्रपञ्चे निर्विण्णः प्रपञ्चातीतं परमेश्वरम् अधिगन्तुं शक्नोति। प्रपञ्चः क्व उपशम्यते यत्र वृत्तीनाम् एकान्ततः विसर्जनं स्यात्। वृत्तिविसर्जनं क्व भवति वीराणां हृदये। वीराणां हृदये यस्मिन् भूमौ वृत्तिः नाम व्यवहारः भवति अंतःकरणे शब्दस्फुरणम् एव व्यवहार इति पदे निर्दिश्यते वेदांत प्रक्रियासु। तो यत्र किमपि प्रपंचे अत्यंत निर्विण्ण बुद्धिः अर्थात ब्रह्म पर्यन्ते आस्तंभ ब्रह्म पर्यंत आब्रह्मस्तंभ पर्यंतेषु कागविष्ठावत्येषाम् अत्यंत तुच्छ बुद्धिः समुत्पन्ना तादृशं वैराग्यं येषां हृदये वर्तते तत्र भवति श्मशानम्। वीरहृद्गतं तत्श्मशानं किं त्वमेव तत्रैव प्रज्ञा जन्यते। यत्र प्रपञ्चे यावत् सत्त्वबुद्धिः तावत् प्रपञ्चे सत्यत्वभ्रमेण जनः प्रेरिताः प्रपञ्चस्य अज्ञान तत् कार्येषु जना तम् अनुधावति। जानानोति कि यत्र प्रपञ्चे नास्ति किमपि तत्र सत्यं किमपि नास्ति तर्हि प्रपञ्चम् अनुधावति। तेन भवति रागः रागप्रेरितः बहिर्मुखतया न सतु धावति।
और तत्रापि राग प्रेरणया एव बाह्य श्मशानादौ यथा ये किं भवति अवघटाः ये चिताभस्मादिकम् उपलिप्य यदि शिवः तर्ह्येव तत्र तिष्ठति कथं शिवं मणिये सन्ति न वा अपगतः अच्छा बॉबी वर्तते जी स्वामी। नित्यभात रुचि विश्वघस्मरं नित्यभात स्वप्रकाशात्मकं यस्य कदानीमपि नित्यमलुब्दृक् शक्तिधाम रूप यत् विश्वघस्मरं यस्य विश्वप्रपञ्चम् आत्मसात् क्रियते यस्मिन् विश्वप्रपञ्चं कवलीकरोति विश्वप्रपञ्च इदन्ता प्रतियोगिनं प्रतियोगित्वेन अहन्तायाः यत् नित्यस्फारः भवति तद्भवति दुर्निरीक्षमपि सन्निकेतनं दुर्निरीक्षं तत् केनापि यावत् प्रपञ्चे इदन्तायाः चैत्यम् अतिरिक्तं तावत् तस्य तत् स्वात्मविश्रान्ति स्थानम् आनन्दं तावत् द्रष्टुं न शक्यते प्रत्यभिज्ञातुं न शक्यते दुर्निरीक्षमपि सन्निकेतनं तर्हि अपि सन्निकेतनं यद् दुर्निरीक्षं तन्न भवति इति न दुर्निरीक्षं निर्वेद विवेक वैराग्यपूर्वकं तत्र सद्भावः तस्य सद्भावः भवति और तादृशं श्मशानं हे भगवती तव एव रूपं नित्य निर्वेद निर्विण्ण रूपिणी भगवती विषय तत्र विषयेन्द्रिय सन्निकर्ष जन्य भोगेभ्यः अतीता भोक्तृभोग्य विभागात् अपि उत्तीर्णं यद् भवत्याः स्वरूपं तादृशं श्मशानं अन्यत् क्व लभ्यते वीरहृद्गतं वीरः वीरसाधकः प्रपञ्चे यस्य मिथ्यात्वनिश्चयदार्ढ्यं मिथ्यात्वनिश्चयः सुदृढं जातं तादृशानां वीर्याणां हृदये भवति श्मशानार्थात् एकान्ततः तत्र वैराग्यात्मिका वृत्तिः या भवति रागे विषयेषु रागः सर्वथा यत्र क्षीयते तद्भवति श्मशानं तत् श्मशानं वीराणां हृदयस्थितं श्मशानं क्षीणवृत्तिः वृत्तीनां यत्र सर्वथा वृत्तिक्षयः विकल्पानां क्षीणासु वृत्तिषु स्वस्वरूपेण अवस्थितस्य वीरस्य हृदये यादृशः विवेकः जन्यते तद् विवेकवृत्त्यवच्छिन्न चैतन्यात्मिका भगवती वर्तते और सा तद्भवति करवीरमीज्यसे करवीररूप श्मशानं तो बाह्ये भवति बहिस्तत् करवीर स्वरूपं महानय प्रकाशे यदुक्तम् और अभ्यन्तरे किं वीरहृद्गतं श्मशानं क्षीणवृत्तिः तत्र वृत्तीनां तत्र चर्या वृत्ति इत्यादीनां क्षीणवृत्तिः अवधूतवृत्तिः आकाशवृत्तिः तत्र सिद्धानां वृत्तयः सन्ति तापि यत्र न विद्यन्ते यस्मिन् श्मशाने तादृशं श्मशानं वीराणाम् एकान्ततः विरक्तानां हृदये यद् विद्यते तद् भगवत्याः एव स्वरूपम् तस्यैव नाम करवीरः करवीर अस्य तु तन्त्रालोके करवीर इत्यस्य काचित् व्युत्पत्तिः अपि वर्तते नैरुक्तिकी व्युत्पत्तिः आगम शास्त्रोक्त व्युत्पत्तिः वर्तते अस्य विचारः श्वः भविष्यति ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्याय चिदात्म